Namaste. I am Samanvita Yes. Pati. Today I would like to recite some slokas from Bhagavad Gita. Sri Krishna Parabrahmane Namaha. Sri Bhagavad Gita. Ada Pradamodhyayaha. Arjuna Vishada Yogaha. Dhritarashtra Uvacha. धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामका पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् यूढम् दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् Yes, very good. पाण्डुपुत्राणाम् आचार्य महतीं चमु यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अद्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तदा कृपया विष्णुम् अश्रुपूर्णाकुलैक्षणम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्गम् अकीर्तिकरमर्जुन त्वय्यमात्महमपादा नैतत्त्वयुपपाद्यते क्षुद्रं हृदय दौर्बल्यं तत्